ॐ श्री त्रिपुरसुन्दर्यै नमः। Saundaryalahari shloka 97-98। गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषे। कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं। प्रकृत्या मूकानाम् अपि च कविता कारणतया यदा धत्ते वाणी मुखकमलताम्बूलरसताम्।